सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमाहात्म्यं 4வது अध्यायं गोकर्णचरित्रं। सूत उवाच अत वैष्णवचित्तेषु दृष्ट्वा भक्तिम् अलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटमण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः। तथा जय जया रावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्करवोऽप्यभूत्। तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽध्यविलोकितो मया मूढाच्छटायि पशुपक्षिणोऽत्र सर्वेभिः निष्पापतमा भवन्ति। अतो नृलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अगौघविध्वंसकरं तथैव कथा समानां भुवि नास्ति चान्यत्। के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमाराऊचुः ये मानवः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गताः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते। सत्येन हीनाः पितृमातृदूषकाः दृष्णाकुलाश्चाश्रमधर्मवर्जिताः येदाम्बिका मत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते। पञ्चोग्रपापाश्चलछद्मकारिणः क्रूरः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते। कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शटाहटेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते। अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते। तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनम् उत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया दुन्दुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतोः प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामास्तयोरासन् न सुखाय गृहादिकं पश्चाद्धर्माः समारब्धाः ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा। धनार्धं धर्ममार्गेण
ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा सद्विजो दुःखाद् गृहं त्यक्त्वा वनं गतः मध्याह्नित्रिशितो जातः तडागं समुपेयिवान् पीत्वा जलं निषन्नस्तु प्रजादुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता भलीयसी वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मण उवाच किं ब्रवीमिरिषे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णम् उपभुञ्जते मद्धत्तं नैव गृह्णन्ति प्रीत्या देवाद्विजातयः प्रजादुःखेन शून्योऽहं प्राणां त्यक्तुम् इहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्द्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानापत्न्यस्य किमतो जीवितेन मे इत्युक्त्वा सरुरोधोच्चैः तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाबुद्धरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चाद् विप्रंवूचे सविस्तरं यत्रुवाच मुञ्जाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाध्य त्यज संसारवासनां शृणु विप्रमया तेभ्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्ततेः सघरो दुःखम् अवापाङ्गः पुरा तथा रेमुञ्चाद्य कुटुम्बाशां सन्न्यासी सर्वथा सुखम् ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्यजाम्यहं प्राणान् त्वदघ्रीशोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विदिलीकविमार्जनात् न यास्यसि सुखं पुत्राद् यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम् तस्याग्रहं समालोक्य फलम् एकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयाधानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रो अतिनिर्मलः एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यगृहे च रुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेन गर्भः स्याद् गर्भेणोदरवृद्धितां स्वल्पभक्षं ततो शक्तिः गृहकार्यं कथं भवेत् दैवाद् धरी व्रजेद् ग्रामे
पलायोद्गर्भिणी कथं शोकवन्निवसेद्गर्भः तं कुक्षेः कथमुत्सृजेत् तिर्यच्छेदागतो गर्भः तथा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दाया मयि सर्वस्वं ननान्धा संहरेत्तथा सत्यशौचाधिनियमो दुराराध्यः स दृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तयेरितम् एकदा भगिनी तस्याः तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महती मे दुर्बला तेन दुःखेन यनुजे करवाणि किं सा ब्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं सगर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकं षाण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलम् अर्पयद्धिन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः अत कालेन सा नारी प्रसूता बालकं तथा आनीय जनको बालं रहस्ये दुन्दुलिं ददौ तया च कथितं भर्त्रे प्रसूतसुखमर्भकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्मविधाय च गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम् मत्स्वसुश्च प्रसूताया मृतो बालस्तु वर्तते तामाकार्य गृहे रक्ष साथिर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाममात्रा प्रतिष्ठितं त्रिमासे निर्गते चात साधेनुः सुषुवेर्भगम् सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमाददे मत्वाश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः भाग्योदयो अधुना जात आत्मदेवस्य पश्यत देन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातो तरुणौ तनयावुभौ गोकर्णः पण्डितो ज्ञानी दुन्दुकारी महाकलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनम् शौरः सर्वजनद्वेषी परवेश्मप्रदीपकः लालनायार्पकान् धृत्वा सद्यः कूपे न्यपादयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तश्वसङ्गतः तेन वेश्याकुसङ्गेन पित्र्यं वित्तं तु नाशितं एकदा पितरोत्थाढ्य पात्राणि स्वयमाहरत्
तत्पिता कृपणः प्रोचैः धनहीनो रुरोधः वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणां त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशं न चेन्द्रस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेर्येकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहं षटः कर्मणा पतितो नूनं मामुद्धृतदयानिधे गोकर्ण उवाच देहेऽस्ति मां सरुधिरे अभिमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यान्निशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जयि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवागतारसमहो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरानुदिनं परिचर्ययासौ श्रीकृष्णमापनियतं दशमस्य पाठात्। ॐ इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।